काशान्तु बहवो विघ्ना काशीवासवियोजकाः तच्छान्त्यर्थं धुन्धिराजः प्रयत्नतः अष्टोत्तरशतैर्दिव्यैः गणेशस्यैव नामभिः कर्तव्यमतियत्नेन नवदूर्वाङ्कुरार्पणम् हिरण्मयतनुं शुद्धम् सर्वासि हरमव्ययम् वरदम् गणपं ध्यात्वा पूजाकार्या प्रयत्नतः ऋषिर्विघ्नेश इत्यादि नाम्नां सर्वेश्वर देवता विघ्नराजोऽत्र छन्दोनुष्टो शुभप्रदम् सर्वप्रत्यूहशमनम् फलं शक्तिसुधात्मिका कीलकं गणनाथस्य पूजाकार्येति कामदा विघ्नेशो विश्ववदनो विश्वचक्षुर्जगत्पतिः हिरण्यरूपः सर्वात्मा ज्ञानरूपो जगन्मयः ऊर्ध्वरेता निधिरनामयः सर्वज्ञः सर्वगशान्तो गजास्यो विगतज्वरः विश्वमूर्तिरमेया विश्वाधारसनातनः सामगानप्रियो सत्त्वाधारस्तु रादिपः
क्रमः नियतो निर्मलः पुण्यः कामदः कान्तिदः कविः कामरूपः कमलाक्ष कलाधरः सुमुख शर्मदा शुद्धो मूषकाधिपवाहनः दीर्घतुण्डधर शूर्पकर्णः पवन पावनो वरः योगीशो योगी वन्द्याघ्रिः उमासु एकदन्तो महाग्रीवः शरण्यसिद्धिसेवितः सिद्धिदः करुणासिन्धुर्भगवान् भव्यविग्रहः विकटः कपिलो ढुन्धिः उग्रो भीमो हरशुभः गणाध्यक्षो गणाराधो गणेशो ज्योतिस्वरूपो भूतात्मा धूम्रकेतुरनाकुलः कुमार गुरुरानन्दो हेरम्बो बालदूर्वाङ्कुरप्रियः भालचन्द्रो विश्वधामा शिवपुत्रो विनायकः Thank you.
तोषणीय प्रयत्नेन वक्रतुंडो विनायकः। प्रदक्षिण नमस्कारा दिव्य तन्नाम संख्यया कर्तव्या नियतं शुद्धैः मौन व्रत परायण ततस्संतर्प्य विधिवत् शैवान् ब्राह्मणसत्तमान् पुनरभ्यर्च्य विघ्नेशं नीमं मन्त्रमुनि सुराराध्य सूर्यकोटि समप्रभा निर्विघ्नेनैव सततं काशीवासं प्रयच्छ मे इति प्रार्थ्य विधिवत् पूजां कृत्वा पुनर्मुदा नमस्कृत्वा प्रसाद्येनं गच्छेद् धुन्धिविनायकम् कर्तव्यं विधिपूर्वकं तत्रैव च विशेषेण पूजां कृत्वा ततः परं पूजनी विनायकः। क्षिप्रसिद्धिप्रदं क्षिप्र गणेशं सुरवन्दितं संपूज्य पूर्ववत् सम्यक् गच्छेदाशा विनायकम् आशा विनायकं सम्यक् पूजयित्वा ततः परं अर्कविघ्नेश्वर सम्यक् पूजनीयप्रयत्नतः पूर्ववत् पूजनीयस्यात् ततः सिद्धिविनायकः पूजनीयस्ततः सम्यक् चिन्तामणिविनायकः सेवाविनायकोऽप्येवं सम्पूज्यस्तदनन्तरं दुर्गाविनायकस्यापि पूजाकार्यात् ततः परम्।
तैः शैवाः शङ्करतत्त्वज्ञाः भोजनीयाः प्रयत्नतः एवं सम्पूजिताः सम्यक् प्रीता पूजितो गणनायकः
रहस्यांतर्गत काशी महात्म्ये हर गौरी संवादे गणेशाष्टोत्तर शतनामार्चन स्तोत्रम्